सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कुलस्य आचारः। आसीत् कश्चन चातकशिशुः। कदाचित् सः महत्या तृषया पीडितः अभवत्। सः मातुः समीपं गत्वा अवदत्, अम्बा, अहं तटाकजलं पातुमिच्छामि इति। वत्स, अस्मत्कुलीयाः तटाकजलं न पिबन्ति। मेघजलपायिनः वयम्। एषा अस्माकं कुलस्य आचारः। अतः तटाकजलं न पातव्यम् इति अबोधयत् माता। अम्बा, पिपासा तु महती। वृष्टिः कदा भवेत् इति न ज्ञायते। आकाशे मेघाः न दृश्यन्ते। गङ्गाजलं पवित्रम् इति मया श्रुतम्। अतः अहं गङ्गाजलं पास्यामि इति अवदत् चातकशिशुः। तदा माता अवदत्, नैव वत्स, गङ्गाजलम् अपि न पातव्यम्। कुलाचारः न कदापि परित्यक्तव्यः इति। तथापि पिपासां सोढुम् अशक्नुवन् चातकपुत्रः गङ्गानदीं प्रति उड्डयनम् अकरोतेव। गङ्गानदी आसीत् सुदूरे। अतः चातकपुत्रः रात्रियापनाय कस्यचित् कृषिकस्य गृहस्य समीपे अवसत्। कृषिकः आसीत् वृद्धः, आसन्नमरणः च। तस्य पुत्रः तम् अवदत्, तात, अद्य मार्गे मया कश्चन धनस्यूतः लब्धः। तस्य दर्शनात् मया गृहस्य दारिद्र्यं, भवतः चिकित्सार्थं धनस्य आवश्यकता च स्मृता। अतः धनस्यूतग्रहणाय हस्तः प्रसारितः। किन्तु तावता मया स्मृतम्, एतत् न स्वीकरणीयम्। अदत्तस्य धनस्य स्वीकरणं कुलाचारः न अनुमन्यते इति। अतः मया सः धनस्यूतः न स्पृष्टः इति। एतत् श्रुत्वा आसन्नमरणेन वृद्धेन उक्तम्, वत्स, साधु कृतं भवता। अस्माकं कुलस्य आचारं रक्षता भवता कुलगौरवं वर्धितम्। एषोऽहम् इदानीं सुखेन मरिष्यामि। दीर्घायुष्मान् भव इति। चातकेन एतत् सम्भाषणं श्रुतम्। सः अचिन्तयत्, अहो, आसन्नमरणस्य वृद्धस्य तत्पुत्रस्य च कुलाचारे कीदृशी श्रद्धा। मया तु तत्र अश्रद्धा दर्शयमाना अस्ति। मेघजलम् एव पातव्यम् इत्येषः आचारः धिक्कृतः मया अनुचितम् एतत्। गङ्गाजलम् अपि न पातव्यम् मया इति। ततः प्रतिनिवृत्तः सः नीडम् प्रत्यागत्य मातरं सर्वम् अवदत्। माता च महान्तं सन्तोषं प्रकटितवती। ततः अल्पे एव काले वृष्टिः जाता। चातकस्य तृषा अपगता।